राम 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 सर्वेभ्यः स्वागतम. Welcome to class 22 of Bhagavata Bhava. We shall begin with the Dhyana Shlokas. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. Today we are beginning with Dhruva Stuti. Yon Dhruva Uvacha. ध्रुव उवाच ध्रुव उवाच योऽन्तः प्रविश्य योऽन्तः प्रविश्य योऽन्तः प्रविश्य मम वाचं मम वाचं मम वाचम् इमां प्रसुप्ताम् इमां प्रसुप्ताम् इमां प्रसुप्ताम् सञ्जीवयति. सञ्जीवयति सञ्जीवयति अखिल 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 शक्तिधरः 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 स्वधाम्ना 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 अन्यांश्च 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 हस्तचरण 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 श्रवणत्वगादीन् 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 प्राणान्नमः. प्राणान्नमः प्राणान्नमः भगवते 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 पुरुषाय तुभ्यम् पुरुषाय तुभ्यं पुरुषाय तुभ्यं योऽन्तः प्रविश्य योऽन्तः प्रविश्य योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् मम वाचमिमां प्रसुप्तां मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल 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 शक्तिधरस्वधाम्ना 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 अन्यांश्च हस्तचरण अन्यांश्च हस्तचरण अन्यांश्च हस्तचरण श्रवणत्वगादीन् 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 प्राणान्नमो भगवते प्राणान्नमो भगवते प्राणान्नमो भगवते पुरुषाय तुभ्यम् पुरुषाय तुभ्यं पुरुषाय तुभ्यं योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना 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 अन्यांश्च हस्तचरणश्रवणत्वगादीन् अन्यांश्च हस्तचरणश्रवणत्वगादीन् अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्
प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् ध्रुव उवाच ध्रुव उवाच योऽन्तः प्रवृ योऽन्- योऽन्तः प्रविश्य मम योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव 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 भगवन् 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 इदमात्मशक्त्या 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 मायाख्यया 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 उरुगुणया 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 महदाद्यशेषम् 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 सृष्ट्वानुविश्य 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 पुरुषः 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 तदसद्गुणेषु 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 नानेव दारुषु नानेव दारुषु नानेव दारुषु विभावसुवत् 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 विभासि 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 एकस्त्वमेव भगवन् एकस्त्वमेव भगवन् एकस्त्वमेव भगवन् इदमात्मशक्त्या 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 मायाख्ययोरुगुणया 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 महदाद्यशेषम् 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 सृष्ट्वानुविश्य पुरुषः सृष्ट्वानुविश्य पुरुषः सृष्ट्वानुविश्य पुरुषः तदसद्गुणेषु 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 नानेव दारुषु नानेव दारुषु नानेव दारुषु विभावसुवद्विभासि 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 एकस्त्वमेव भगवन्निदमात्मशक्त्या एकस्त्वमेव भगवन्निदमात्मशक्त्या एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् मायाख्ययोरुगुणया महदाद्यशेषम् मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु
सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि नानेव दारुषु विभावसु वद्विभासि नानेव दारुषु विभावसु वद्विभासि एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया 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 वयुनया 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 इदमचष्ट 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 विश्वम् विश्वं विश्वं सुप्तप्रबुद्धः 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 इव नाथ इव नाथ इव नाथ भवत्प्रपन्नः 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 तस्यापवर्ग्यशरणम् तस्यापवर्ग्यशरणं तस्यापवर्ग्यशरणं तव पादमूलम् तव पादमूलं तव पादमूलं विस्मर्यते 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 कृतविदा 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 कथमार्तबन्धो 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 त्वद्दत्तया वयुनया त्वद्दत्तया वयुनया त्वद्दत्तया वयुनया इदमचष्टविश्वम् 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 सुप्तप्रबुद्ध इव सुप्तप्रबुद्ध इव सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः नाथ भवत्प्रपन्नः नाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणं तव तस्यापवर्ग्यशरणम् तस्यापवर्ग्यशरणं तस्यापवर्ग्यशरणं तव पादमूलम् तव पादमूलं तव पादमूलं विस्मर्यते कृतविदा विस्मर्यते कृतविदा विस्मर्यते कृतविदा कथमार्तबन्धो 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 त्वद्दत्तया वयुनयेदमचष्टविश्वम् त्वद्दत्तया वयुनयेदमचष्टविश्वम् त्वद्दत्तया वयुनयेदमचष्टविश्वम् सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणं तव पादमूलम् तस्यापवर्ग्यशरणं तव पादमूलं तस्यापवर्ग्यशरणं तव पादमूलम् विस्मर्यते कृतविदा कथमार्तबन्धो विस्मर्यते कृतविदा कथमार्तबन्धो
विस्मर्यते कृतविदा कथमार्तबन्धो त्वद्दत्तया वयुनयेदमचष्टविश्वम् सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलम् विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयः नूनं विमुष्टमतयः नूनं विमुष्टमतयः नूनं विमुष्टमतयः तव मायया ते तव मायया ते तव मायया ते ये त्वां ये त्वां भवाप्यय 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 विमोक्षणम् विमोक्षणं विमोक्षणम् अन्यहेतोः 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 अर्चन्ति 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 कल्पकतरुं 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 कुणपोपभोग्यम् कुणपोपभोग्यं कुणपोपभोग्यम् इच्छन्ति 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 यत्स्पर्शजम् यत्स्पर्शजं यत्स्पर्शजं निरयेऽपि नृणाम् निरयेऽपि नृणां निरयेऽपि नृणां नूनं विमुष्टमतयः नूनो विमुष्टमतयः नूनो विमुष्टमतयः तव मायया ते तव मायया ते तव मायया ते ये त्वां भवाप्यय ये त्वां भवाप्यय ये त्वां भवाप्यय विमोक्षणमन्यहेतोः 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 अर्चन्ति कल्पकतरुम् अर्चन्ति कल्पकतरुम् अर्चन्ति कल्पकतरुम् कुणपोपभोग्यम् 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 इच्छन्ति यत्स्पर्शजम् इच्छन्ति यत्स्पर्शजम् इच्छन्ति यत्स्पर्शजम् निरयेऽपि नृणाम् निरयेऽपि नृणां निरयेऽपि नृणाम् नूनं विमुष्टमतयस्तव मायया ते नूनो विमुष्टमतयस्तव मायया ते नूनो विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः ये त्वां भवाप्यय विमोक्षणमन्यहेतोः ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजन्निरयेऽपि नृणाम् इच्छन्ति यत्स्पर्शजन्नृ इच्छन्ति यत्स्पर्शजन्निरयेऽपि नृणाम् इच्छन्ति यत्स्पर्शजन्निरयेऽपि नृणाम् नूनो विमुष्टमतयस्तव मायया ते विमुष्ट शकार sorry. विमुष्टम् नूनो विमुष्ट
दुष्टमतयस्तव मायया ते ये त्वां भवाप्ययविमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजन्निरयेऽपि नृणाम् या निर्वृतिः या निर्वृतिः या निर्वृतिः तनुभृताम् तनुभृतां तनुभृतां तव पादपद्म तव पादपद्म तव पादपद्म ध्यानात् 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 भवज्जन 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 कथाश्रवणेन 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 वा स्यात् वा स्यात् वा स्यात् सा ब्रह्मणि सा ब्रह्मणि सा ब्रह्मणि स्वमहिमन्यपि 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 नाथमाभूत् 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 किन्त्वन्तकासि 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 लुलितात् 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 महतां विमानात् महतां विमानात् पततां विमानात् पततां विमानात् पततां विमानात् या निर्वृतिस्तनुभृताम् या निर्वृतिस्तनुभृतां या निर्वृतिस्तनुभृतां तव पादपद्म तव पादपद्म तव पादपद्म पादपद्मध्यानात् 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 भवज्जनकथाश्रवणेन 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 वा स्यात् वा स्यात् वा स्यात् सा ब्रह्मणि सा ब्रह्मणि सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् स्वमहिमन्यपि नाथमाभूत् स्वमहिमन्यपि नाथमाभूत् किन्त्वन्तकासि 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 लुलितात् पततां विमानात् लुलितात् पततां विमानात् लुलितात् पततां विमानात् या निर्वृतिस्तनुभृतान्तव या निर्वृतिस्तनुभृतान्तव या निर्वृतिस्तनुभृतान्तव पादपद्मध्यानात् पादपद्मध्यानात् पद्मध्यानात् द्वित्वा पादपद्मध्यानात् पादपद्मध्यानात् भवज्जनकथाश्रवणेन
भवज्जनकथाश्रवणेन वा स्यात् भवज्जनकथाश्रवणेन वा स्यात् भवज्जनकथाश्रवणेन वा स्यात् या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात् किं त्वन्तकासि लुलितात् पततां विमानात् किं त्वन्तकासि लुलितात् पततां विमानात् या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात् I will repeat these 5 verses, then we'll move on to contemplation. Dhruva uvacha योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमचष्टविश्वम् सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्ययविमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजन्निरयेऽपि नृणाम् या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात्